अध्यायं भवतां समक्षं श्रीमद्भगवद्गीता धार्मिकग्रन्थस्य श्लोकानां गायनं करोमि। संख्यानां कर्मयोगेन योगिनां ज्यायसि चेत् कर्मनस्ते मता बुद्धे जनार्दन तं किं कर्मणि घोरे मा नियोजयासि केशवः। व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चत्य येन श्रेयोऽहमाप्युहम्। नाहि कष्टे क्षणमपि जातु तिष्ठय कर्म कृत् कार्यते हवशः कर्म सर्वः प्रकृतिजैर्गुणे यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जना स यत्प्रमाणं कुरुते लोकस् तदनुवर्तते। नियतं कुरु कर्म त्वं कर्म ज्यायोः कर्मणा शरीरयात्रापि चेते न प्रसिद्येद कर्मणः। अन्ना भवन्ति भूतानि पर्जन्यादन संभवः यज्ञा भवति पर्जन्यो यज्ञः कर्म समूहः। प्रकृते क्रियमानानि गुणे कर्माणि सर्वश अहंकार विमूढात्मा कर्ताहमिति मन्यते। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानिलेन च। एवं बुद्धै परं बुद्ध्वा संसभ्यात्मानमात्मना जहि शत्रु महाबाहु कामरूपं दुरासदम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हय अद्यायुर्निद्रायारमो मोघं पात्स जीवति। धन्यवाद।